श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ समिद्धो अञ्जन्कृतरं मदीनां घृतमग्ने मधुमत्पन्वमानः वाजीवहनवाजनं जातवेदो देवानां वक्षिप्रियमासधस्थम् हृदेनाञ्जन् सम्पथो देवयानान् प्रचारणभाज्यप्येतु देवान् अनुत्वा सप्ते प्रतिषष्टदन्तागस्वधामस्मै यजमानाय धीहि ईड्यष्टासि वन्द्यष्टवासिन्नाशुष्टासि मेध्यष्ट सप्ते अग्निष्ट्वा देवैर्वचभिः सजोषाः प्रेतं वह्निं वहतु जातवेदाः स्तेर्नं बर्हिः सृष्टरे माजुषाणोरपृथप्रथमानं पृथिव्यां देवेभिर्युक्तमदतिः सजोषास्योनं कृण्वाणासु विते दधातु एता उवसुभगा विश्वरूपा विश्वरूपा विपक्षोभिष्टयमाना उदादैः अश्वाः सतीः कवचशृम्भमाणा द्वारो देवी सुप्राजना भवन्तु अन्तरा मित्रावरुणा चरन्ति मुखं जज्ञानामभिसंविधाने उषासा वागुंसु हिरण्येषु शिल्पे अर्धस्कयो न विहसा दयामि प्रथमा वागुं सरथिना सुवर्णा देवौ पश्यन्तो भुवनान् विश्वा अभिप्रियञ्चोदना वाम्यमाना होतारा ज्योतिः प्रतिशा दिशन्ता आदित्यैर्नो भारतीमष्टु यज्ञगुं सरस्वती सह रुद्रैर्न आवीद् इडो बहुता वदभिः सजोषा जज्ञन्नो देवीरमृतेषु धत्ता अष्टावीरं देवकामञ्जजानत्वष्टुरर्वाजायत आशुरश्वः अष्टेदं विश्वं भवनञ्जजानमहोः कर्तारं हयक्षि होतः अश्वो घृते नत्मन्या समक्ता उपदेवागुम् अर्धशः पाथ एतु वनस्पतिर्देवलोकं प्रजानन्नग्निना हव्यास्वदितानि वक्षतु प्रजापतेस्तपसा वावृधानः सद्यो जातो दधिचे यज्ञमग्ने स्वाहा कृतेन हविषा पुरोगायाहि साध्या हविरदन्तु देवाः। ॐ अग्निना रजिमश्नवत्तोषमेव दिवे दिवे यशसं वीरवत्तमम् गोमागुम् अग्ने विमागुम् अश्वी यज्ञो नृवत्सखा सदमिदप्रमृष्यः इडावागुम् एषो असुरप्रजावान् दीर्घो रजः पृथुबुध्नः सभावानु आप्यायस्वसन्ते यत्पष्टारमग्रजं विश्वरूपमुपह्वये अस्माकमस्तु केवलः तन्नस्तुरीपमथपोषयित्नु देवत्पष्टर्विरराणस्य स्वा यतो वीरः कर्मण्यः सुदक्षो युक्तग्राभा जायते देवकामः शिवस्त्वष्टरिहागः विभुः पोष उतत्मना यज्ञे यज्ञेन उदवा विशङ्गरूपः सुभरो वयोधा सृष्टिवीरो जायते देवकामः प्रजान्त्वष्टाविश्यतु नाभिमस्मे अथा देवानामप्येतु पाथः प्रणो देव्यानो दिवः दीपिवागुं सकुं सरस्वतस्तनञ्जो विश्वदर्शतः धुक्षीमहि प्रजामिषम् एते सरस्व ऊर्मयो मधुमन्तो घृतश्च्युतः तेषान्ते सुम्नमीमहे यस्य व्रतं पशवो यन्ति सर्वे यस्य व्रतमुपतिष्ठन्त आपः यस्य व्रते पुष्टिपतिर्निविष्टस्तगुं सरस्वन्तमवसेहुवेम दिव्यगुं सुपर्णं वयसं बृहन्तमपाङ्गर्भं वृषभमोषधीनाम् अभीपतो वृष्ट्या तर्पयन्तन्तगुं सरस्वन्तमवसेहुवेम स्नीवालि पृथुष्टुगेया देवानामसि स्वसा जुषस्व हव्यमाहुदं व्रजान् देवि दिदिढ्ढिनः यासु पाणिस्वङ्गुरिः सुषूमा बहुसूवरि तस्यै विश्वत्न्यै हविस्सिनीवाल्यै जुहोतना इन्द्रं वो विश्वदस्परीन्द्रन्नरः असितवर्णा हरयः सुपर्णामिहो वसानादिवमुत्पतन्ति त आववृत्रन् सदनानि कृत्वादिपृथिवी घृतैर्व्युद्यते हिरण्यकेशो रजसो विसारे हृद्धुनिर्वात इव ध्रजीमान् शुचिभ्राजा उषसो न वेदा यशस्वतीरपस्युभो न सत्याः ताते सुपर्णा अमिनन्त एवैः कृष्णो नो नाववृषभो यदीदम्